अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। संसदः अर्थसङ्कल्पसत्रम् आलक्ष्य आचर्यमाणायाः चर्चायाः वित्तमन्त्रिपदासीना निर्मला सीतारमणः अद्य प्रत्युत्तरं प्रदास्यति। जुलाई मासस्य 23 दिनाङ्के वित्तपत्रं प्रस्तुतवती आसीत् वित्तमन्त्री। प्रधानमंत्री नरेंद्र मोदी जर्नी टुवर्ड्स विकसित भारत इत्येतं सम्मेलनं सम्बोधयिष्यति। ऐषमः केन्द्रीयार्थसङ्कल्पपत्र प्रस्तुतेः अनन्तरं समाचर्यमाणे एतस्मिन् सम्मेलने विभिन्नक्षेत्रैः सम्बद्धाः जनाः सहभागितां समाचरिष्यन्ति। दिल्ली स्थिते 30 हजारी कोर्ट इति न्यायालये प्रशिक्षणकेन्द्र दुर्घटनायाः आरोपिणां मुक्तियाचिकामालक्ष्य भवेत् वादश्रवणम्। गृहमन्त्रालयद्वारा संघटिता समितिः 30 दिनाभ्यन्तरे एव प्रस्तोष्यति प्रतिवेदनम्। तत्रैव दुर्घटनामालक्ष्य प्रवर्तमानमस्ति छात्राणां प्रदर्शनम्। योगी प्रशासनम् अद्य नवं प्रथमं च अनुपूरकवित्तपत्रं सदनसम्मुखं प्रस्तोष्यति। गतदिने उपस्थापिते विधेयके लव जिहाद इति प्रकरणे आजीवनं कारावासदण्डस्य प्रस्तावः प्रस्तुतं गतः। पेरिस ओलंपिक इति प्रतियोगितायाम् अद्य भारतं पुनरपि प्राप्नुयात् पदकार्जनावसरम्। मनु भाकर सरबजोत सिंह समन्वितं युगलं लक्ष्यभेदक्रमे कांस्यपदकार्जनं मनसा सोत्साहम् अवतरिष्यति क्रीडाङ्गणे। अथ अन्ते सूर्या इत्येतस्य नेतृत्वे श्रीलङ्कादलं पराजेतुं खेलिष्यति भारतीयं दलम्। 0 विरुध्य स्पर्धाद्वयेन अग्रत्वं भजमानस्य भारतीयदलस्य उत्साहः चरमं स्पृशति। वार्ताः विस्तरेण। केन्द्रीय वित्तसङ्कल्पपत्रस्य अभ्युपगमनानन्तरं प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्याम् आयोज्यमानस्य एकस्य सम्मेलनस्य उद्घाटनसत्रे सम्बोधयेत्। अस्य विषयः अस्ति जर्नी टुवर्ड्स विकसित भारत, अर्थात् विकसितभारतं प्रति प्रयाणम्। सम्मेलनस्य आयोजनं भारतीयोद्योगपरिसङ्घः करोति। एतस्य च उद्देश्यं विकासार्थं प्रशासनस्य दृष्टिकोणाख्यापनम्। एतस्यामेव दिशि उद्योगभूमिकायाः रूपरेखायाः प्रस्तुतीकरणं च अस्ति। एतस्मिन् सम्मेलने उद्योगक्षेत्रेण, प्रशासनेन, राजनैतिकसमुदायेन, विशेषज्ञसमुदायेन च सम्बद्धाः सहस्राधिकाः प्रतिभागिनः सम्मिलिताः भवेयुः। एतेन सहैव देशस्य विदेशानां च विभिन्नेभ्यः CII केन्द्रेभ्यः जनाः सम्मेलने एतस्मिन् सम्मिलिताः भवेयुः। दिल्ल्याः ओल्ड राजेंद्र नगर स्थिते प्रतियोगी परीक्षा प्रशिक्षण केन्द्रे जातायाः दुर्भाग्यपूर्ण घटनायाः उच्चस्तरीयम् अन्वेषणं भविष्यति। गृहमन्त्रालयेन अन्वेषणार्थम् एका समितिः संरचिता अस्ति। समितिः एषा घटनायाः कारणानि अन्वीक्ष्य उत्तरदायित्वं निश्चितं कुर्यात्, विविधोपायान् च सूचयेत्, नीतिगतपरिवर्तनाय अपि परामृशेत्। समित्याम् एतस्याम् आवासनगरीय प्रकरणमन्त्रालयस्य अतिरिक्तसचिवः, गृहमन्त्रालयस्य प्रमुखसचिवः, दिल्ली प्रशासनं, विशेषारक्षि आयुक्तः, दिल्ल्यारक्षिबलम्, अग्निशमनपरामर्शदाता अथ गृहमन्त्रालयस्य संयुक्तसचिवः संयोजकत्वेन भविष्यन्ति। गृहमन्त्रालयेन समितिः विरच्य कथितं यत् दुर्घटना किमर्थम् अभवत्, के एतस्याः उत्तरदायिनः सन्ति अथ आगामिषु दिनेषु एतादृशीनां दुर्घटनानां कथम् अवरोधः भवेत् इत्येतेषाम् अन्वीक्षणं कृत्वा समितिः वृत्तं समर्पयेत्। सहैव उक्तं यत् समितिः स्वप्रतिवेदनं 30 दिनेषु समर्पयेत् इति।
दिल्ली स्थिते IIT इति भारतीय प्रौद्योगिकी संस्थाने केन्द्रीय मन्त्री भूपेन्द्र यादवः आइडियाज़ फॉर लाइफ इत्येतस्य वेब फलकस्य शुभारम्भं कृतवान्। अत्रावसरे सः उक्तवान् यत् आइडियाज़ फॉर लाइफ इत्येषः एकः महत्त्वपूर्णः पदक्रमः अस्ति यद्धि देशस्य युवभ्यः नवाचारकर्तृभ्यः च एकं तादृशं मञ्चं प्रदास्यति यत्र ते स्वीयं चिन्तनं विचारं च प्रस्तोष्यन्ति। केन्द्रीय मन्त्री भूपेन्द्र यादवः आशामभिव्यक्तवान् यत् एतदभियानं नवविचाराणाम् अथ समाधानानाम् उपस्थापने सहायकं सेत्स्यति। सहैव भविष्ये अस्माकं पर्यावरणसंरक्षणमपि महत्त्वपूर्णां भूमिकां निर्वक्ष्यति। मिनिस्ट्री ने आइडिया फॉर लाइफ ये इनिशिएटिव शुरू किया है। 45 दिन तक चलने वाले इस कार्यक्रम में देश के सभी यूनिवर्सिटीज़ से, IIT से, IIM से, NLU से 7 बड़े इश्यूज़ पर वाटर को सेव करने के लिए, हेल्दी लाइफस्टाइल के लिए, ई वेस्ट के लिए, इलेक्ट्रॉनिक वेस्ट के लिए, रिसाइकिल के लिए, सॉइल के लिए अलग अलग हमने आइडियाज़ आमंत्रित किए हैं। इस कार्यक्रम का उद्देश्य है कि हमारे यूथ, हमारे इंस्टीट्यूशन मिशन लाइफ के साथ जुड़ करके अपने आइडियाज़ दें। 45 दिन चलने वाले इस अभियान के लिए हमने NIC पे एक पोर्टल भी बनाया है। दिल्ल्याः राजेन्द्रनगरे प्रतियोगी परीक्षा प्रशिक्षणकेन्द्रे जातायां दुर्घटनायां गतदिने संक्षिप्तचर्चा राज्यसभायामपि अभवत्। भाजपादलीयः सांसदः सुधांशुः त्रिवेदी राज्यसभायाम् एतस्मिन् विषये चर्चयन् दुःखं प्रकटितवान्। सहैव दिल्ली प्रशासनस्य कार्यनिष्ठाम् आलक्ष्य अपि प्रश्नं कृतवान्। केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः अपि राज्यसभायां प्रतियोगी परीक्षा प्रशिक्षणकेन्द्र घटनायां चर्चां कृतवान्। चर्चावधौ सः उक्तवान् यत् घटनाम् इमाम् आलक्ष्य राजनीतिः उपेक्षा वा नैव करणीया, अपि दायित्वं स्वीकृत्य कार्याचरणं करणीयम्। तदा नाम समस्यायाः समाधानं स्यात्। एतस्मिन्नेव ओल्ड राजेन्द्र नगर प्रशिक्षणकेन्द्र दुर्घटना प्रकरणे प्रतियोगी परीक्षायाः सज्जतां कुर्वता एकेन युवकेन प्रधान न्यायाधीशं प्रति पत्रं विलिख्य छात्राणां सुरक्षायाः अभियाचना कृता। दिल्ल्याः मुखर्जीनगरे स्थित्वा संघलोकसेवायोगस्य परीक्षायाः सिद्धतां कुर्वन् असौ अविनाश दुबेः त्रयाणाम् अभ्यर्थिनां मृत्योः उत्तरदायी लोकान् विरुध्य कठोरदण्डश्रावणस्य पृष्टवान् अस्ति। जापान देशे संयुक्त राज्य अमेरिका, ऑस्ट्रेलिया, जापान, भारत देशानां मध्ये आयोज्यमाना क्वाड इति मन्त्रणा सम्पन्ना। मन्त्रणायाः अनन्तरं चतुर्भिः अपि देशैः संयुक्तं वक्तव्यं प्रकाशितम्। चीन देशम् आलक्ष्य प्रकाशिते संयुक्त वक्तव्ये नेतृभिः प्रतिपादितं यत् वैश्विकं हितम् उद्दिश्य अन्ताराष्ट्रिय व्यवस्थायाम् अथ समन्वित समाह्वानेषु चर्चा, विचारविमर्शः च समाचरितः। मन्त्रणायां भारत प्रशांत क्षेत्रेण अथ अन्य देशैः समं च स्थिरता समृद्ध्यर्थं योजनाः प्रस्तुतं गताः। तत्रैव नेतृभिः कथितं यत् पूर्ववर्ती दक्षिण चीन सागरस्य स्थितिविषये गंभीरत्वेन चिन्तिताः स्मः। एकपक्षीयं बलात्कृतं गतं कार्याचरणपुरस्सरं स्थितेः परिवर्तनप्रयासं कुर्वतः प्रति वयं कठोरं विरोधं प्रकाशयिष्यामः। दक्षिण चीन सागरे बलात् आचरिष्यमाणे युद्धाभ्यासविषये अपि चिन्तां यथावस्थमेव वयं प्रकटयिष्यामः। नवदिल्ली स्थिते मानेकशॉ सेंटर इति भवने 20-प्रतिविंशति वर्षात्मक राष्ट्रिय शिक्षा नीतेः 4 वर्षपूर्तिमालक्ष्य अखिल भारतीय शिक्षा समागम कार्यक्रमस्य आयोजनं समाचरितम्। शिक्षा समागमे तत्र केन्द्रीय मन्त्री राष्ट्रिय शिक्षा नीतेः 4 वर्षात्मकं स्वीयम् अनुभवं संविभाजितवान्। अत्रान्तरे अनेके महत्वपूर्णाः उपक्रमाः उद्घाटितं गताः। सममेव शिक्षामंत्री द्वारा अनेकाः महत्वपूर्णाः घोषणाः अपि कृतं गताः, यत्र केन्द्रीय शिक्षा राज्यमंत्री जयंत चौधरीः अथ सुकांत मजूमदारः अथ देशस्य विभिन्नस्थलेभ्यः समागताः प्रतिष्ठिताः शिक्षाविदः, विश्वविद्यालयानां कुलपतयः, छात्राः च उपस्थिताः आसन्। पेरिस ओलंपिक इति प्रतियोगितायाम् अद्य भारतं पुनरपि पदकार्जनावसरं प्राप्नुयात्।
मनु भाकर सरबजोत सिंह समन्वितं युगलं 10 मीटर मिते एयर पिस्टल इति स्पर्धायाः मिश्रितवर्गे लक्ष्यभेदक्रमे कांस्यपदकार्जनमनसा सोत्साहं क्रीडाङ्गणे अवतरिष्यति। भारत श्रीलंका दलयोः मिथः स्पर्धा त्रयान्वितायाः 20-20 प्रतियोगी श्रृङ्खलायाः तृतीया अन्तिमा च स्पर्धा अद्य भवेत्। श्रृङ्खलायां तावत् 0-2 इति अङ्कान्तरालेन अग्रिमस्थितिं भारतीयं दलम् आयोजकदलं पराजेतुं क्रीडाङ्गणे अवतरेत्। भारतेन एतावता श्रृङ्खलायाम् उत्तमं प्रदर्शनं क्रियमाणमस्ति। नूतन प्रशिक्षकस्य गौतम गंभीर इत्येतस्य दलनायकस्य च सूर्यकुमारस्य नेतृत्वे भारतीयं दलं भद्रं प्रदर्शनं कुर्यात् इति आकल्यमानम् अस्ति। एषा स्पर्धा श्रीलङ्कादेशस्य पल्लेकेले क्रीडाङ्गणे सायं 7 वादने आरभेत। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।